वाणी वाचस्पतिरप्यवदितबिभुर्मुक्तकण्ठः सस्यादिष्टार्थलाभे सुतमिव सततं पातितं सा च देवी सौभाग्यं तस्य लोके प्रभुपतिकविता विघ्नमस्तं प्रयाति निर्विघ्नं तस्य विद्या प्रभुपति सततं चाश्रुतग्रन्थबोधः कीर्तिस्त्रैलोक्यमध्ये निवसति वदने शारदा तस्य साक्षात् दीर्घायुर्लोकपूज्या सकलगुणनिधिः सन्ततं राजमान्यो भाग्येभ्यः सम्प्रसादात् त्रिजगति विजयी जायते सत्सभासु ब्रह्मचारी प्रतिमौनी त्रयोदश्यां निरामिषः सारस्वतो जनः पाठात् सकृतिष्टार्थलाभवान् पक्षद्वये त्रयोदश्यामेकविंशतिसङ्ख्यया अविच्छिन्नः पठे धीमान् ध्यात्वा देवीं सरस्वतीं सर्वपापविनिर्मुक्तः शुभगोलोकविश्रुतः वाञ्छितं फलमाप्नोति लोकेऽस्मिन्नात्र संशयः ब्रह्मणेति स्वयं प्रोक्तं सरस्वत्याः स्तवं शुभं प्रयत्नेन पठेन्नित्यं सोऽमृतत्वाय कल्पते